जय माँ कुलदेवी। जब बार बार बिना कारण विपत्तियां आती हों, जब हर उपाय असफल लगे और जब जीवन में कोई दैवी भय बार बार दस्तक दे, तब केवल एक शक्ति है जो रक्षा करती है, गुप्त कुलदेवी। यह गुप्त कुलदेवी संकट नाशन स्तोत्र उन संकटों के विरुद्ध है जो दिखते नहीं पर असर करते हैं। इस पाठ को नित्य श्रद्धा पूर्वक करने से वंश पर छाया अदृश्य भय और पीढ़ियों का कष्ट शांत हो जाता है। तो चलिए प्रारंभ करते हैं कुल देवी का यह दिव्य स्तोत्र पाठ। श्री गुप्त कुल देवी संकट नाशन स्तोत्रम्। सर्वारंभे विघ्नरूपे संकटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडा विनाशिनी संकटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनी गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडा विनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनी गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडा विनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनी गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी। तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडाविनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनी गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडाविनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनी गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च। ग्रहपीडा विनाशिनी। सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी। शत्रुनाशिनि गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी। तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा। निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः। भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये। निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि। सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः। तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं। गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडा विनाशिनी। सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी। शत्रुनाशिनि गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी। तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा। निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः। भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये। निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि। सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः। तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं। गुप्तरूपेण रक्षायै कुलदेवी नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडा विनाशिनी। सङ्कटानां हर्त्रे त्वं कुलदेवी नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी। शत्रुनाशिनि गुप्ते कुलदेवी नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी। तामसीं दुर्गां जगद्रक्षां कुलदेवी नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा। निगूढशक्तिसंयुक्ते कुलदेवी नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः। भीतमनसाम् आधारं कुलदेवी नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये। निशाकाले प्रार्थ्ये त्वं कुलदेवी नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि। सप्तजन्मरक्षा त्वं कुलदेवी नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः। तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवि नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडाविनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवि नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनि गुप्ते कुलदेवि नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवि नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवि नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवि नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवि नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवि नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवि नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडाविनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवि नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनि गुप्ते कुलदेवि नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवि नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवि नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवि नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवि नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि सप्तजन्मरक्षा त्वं कुलदेवि नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। सर्वारम्भे विघ्नरूपे सङ्कटनाशनासि त्वं गुप्तरूपेण रक्षायै कुलदेवि नमोऽस्तु ते। रात्रौ दुःस्वप्नदोषे च ग्रहपीडाविनाशिनी सङ्कटानां हर्त्रे त्वं कुलदेवि नमोऽस्तु ते। अपमृत्युहरा देवी बालवृद्धहितैषिणी शत्रुनाशिनि गुप्ते कुलदेवि नमोऽस्तु ते। गुह्यपीडाहरं रूपं भूतदोषविनाशिनी तामसीं दुर्गां जगद्रक्षां कुलदेवि नमोऽस्तु ते। व्याधिबाधाविनाशाय मन्त्रतन्त्रविशारदा निगूढशक्तिसंयुक्ते कुलदेवि नमोऽस्तु ते। यस्याः स्मरणमात्रेण क्षयं याति भयार्णवः भीतमनसाम् आधारं कुलदेवि नमोऽस्तु ते। कुलदोषविनाशाय गुप्तपापप्रशान्तये निशाकाले प्रार्थ्ये त्वं कुलदेवि नमोऽस्तु ते। सर्वसङ्कटनाशाय कुलरक्षा करिष्यसि। सप्तजन्मरक्षा त्वं कुलदेवि नमोऽस्तु ते। यः पठे स्तोत्रमेतत्तो भक्तिपूर्वं शनैः शनैः तस्य कुलं भवेत् शुद्धं सङ्कटं नैव जायते। श्रीगुप्तकुलदेवी सङ्कटनाशन स्तोत्रं श्रीकुलदेव्यार्पणमस्तु।